नमस्ते सम्मतिवार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळसर्वकारस्य तिरुवोणं लोटरी बम्बर् जेता श्री शरत् स्वस्य चिडिगा SBI तुरवूर् शाखायां समर्पितवान्। 38 वयस्कः सः प्रथमवेलायामेव बम्बर् भाग्यपरीक्षणं करोति स्म। आलप्पुळ नेट्टूर् पेण्टिङ्ग् प्रदर्शनशालायां सः कर्म करोति स्म। विवाहानन्तरम् 18 परं जातस्य षण्मासवयस्कस्य आग्नेयकृष्णस्य भाग्यं भवति इति सः प्रास्थौत्। रोगिणः स्वस्य पितुः आरोग्यसंरक्षणे गृहस्य निर्माणवेलायां सम्पादितस्य धनस्य प्रत्यर्पणे च प्रामुख्यं ददाति इति सः अभिप्रैति स्म। भाग्यबम्बर् चिडिगा 500 रूप्यकाणि प्रदाय एव सः स्वायत्तीकृतवान्। प्रथमसम्मानं 25 कोटि रूप्यकाणि, तस्मात् सर्वकारस्य विविधकरात् परं 15 कोटि रूप्यकाणि एव हस्ते लभेत। शबरिगिर्यां विनष्ट सुवर्णफलक व्यवहारे विशेष अन्वेषणं प्रख्याप्य उच्चन्यायालयः शबरिगिरि द्वारपालकशिल्पेषु आवृतेषु सुवर्णेषु 1 किलो उपरि सुवर्णानि विनष्टानि इति मन्यते। उच्चन्यायालयेन प्रख्यापितम् अन्वेषणं केरलसर्वकारं तथा तिरुविताङ्कूर् देवस्वसङ्घं च सममेव प्रतिरोधं प्राप्तम् अस्ति। अतीतदिने देवस्वं मुख्य विजिलेन्स् तथा सेक्यूरिटी ऑफिसर् उच्चन्यायालये समर्पित लेखने देवस्वं संघस्य ऊर्ध्वतले वर्तमानानां प्रधानिनां नामानि सूचितवन्तः इति ज्ञायते। अस्मात् परं प्रधानिनां भागभाजित्वम् अन्वेष्टुम् उच्चन्यायालयेन निर्णयं कृतम् अस्ति। मुख्यक्रमसमाधान उद्योगस्थस्य ADGP H वेङ्कटेश्वरस्य नेतृत्वे एव अन्वेषणं पुरोगच्छति। अस्य साहाय्यार्थं तृश्शूर् रक्षपुरुष अकादमी सह निदेशकः SP च शशिधरमहोदयः एव अन्वेषण अधिकारी। संघे इतराः रक्षपुरुषमेधाविनश्च सन्ति। धन्यवादः।